ओम अथ नवमोऽध्यायः। ओम ऐं ह्रीं क्लीं चामुण्डायै विच्छी। देव्युवाच ओं येभिस्तवैश्च मां नित्यं स्तोष्यते समाहितः तस्याहं सकलां बाधां नाशयिष्याम्यसंशयम्। ओं माधुकैटभनाशिं च महिषासुरघातनं कीर्तयिष्यन्ति ये तद्वद्वधं शुम्भनिशुम्भयोः। ओं अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमम्। ओं न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्थानचापदः भविष्यति न दारिद्र्यं न चैवेष्टवियोजनं। शत्रुतो न भयं तेषां दर्शितो वा न राजतः न शस्त्रानरतो यौघात् कदाचित् सम्भविष्यति। ओं तस्मान् मम इदन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या स्वरं स्वस्तेन महत्। ओं उपसर्गानशेषांस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पातं माहात्म्यं शमयन्मम। ओं यत्रैतत् पठ्यते सम्यक् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थितम्। ओं बलिप्रदाने पूजायाम् अग्निकार्ये महोत्सवे सर्वं ममैतच्चरितम् उच्चार्यं श्राव्यमेव च। ओं जानता जानता वापि बलिपूजां तथा कृतां प्रतीक्षिष्याम्यहं प्रीत्या वह्ने होमं तथा कृतम्। ओं शरत्काले महापूजा क्रियते या च वार्षिकी तस्यां ममैतन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वबाधाविनिर्मुक्तो धनधान्यसमन्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। ओं श्रुत्वा ममैतन्माहात्म्यं तथा चोत्पत्तयः शुभः पराक्रमं च युद्धेषु जायते निर्भयः पुमान्। ओं रिपवः संक्षयं यान्ति कल्याणं चोपपद्यते नन्दते च कुलं पुंसां माहात्म्यं मम शृण्वताम्। ओं शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु माहात्म्यं शृणुयान् मम। ओं उपसर्गाश्च मञ्यान्ति ओं ग्रहपीडाश्च दारुणाः। ओं दुःस्वप्नं च नृभिर्दृष्टं सुस्वप्नमुपजायते। ओं बालग्रहाभिभूतानां बालानां शान्तिकारकम्। ओं सङ्घातभेदे च नृणां मैत्रीकरणमुत्तमम्। ओं दुर्वृत्तानामशेषाणां बलहानिकरं परम्। ओं रक्षोभूतपिशाचानां पठनादेव नाशनम्। ओं सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकम्। ओं पत्रपुष्पौषधूपैश्च गन्धदीपैस्तथोत्तमैः विप्राणां भोजनैर्होमैः प्रोक्षणीयैरहर्निशम्। ओं अन्यैश्च विविधैः भोगैः प्रदानैर्वत्सरेण या प्रीतिर्मे क्रियते सास्मिन् सकृदुच्चरिते श्रुते। ओं श्रुतं हरति पापानि ओं तथा रोग्यं प्रयच्छति। ओं रक्षां करोतु भूतेभ्यो जन्मनां कीर्तनं मम। ओं युद्धेषु चित्तं यन्मे दुष्टदैत्यनिबर्हणं तस्मिन् श्रुते वैरिकृतं भयं पुंसां न जायते। ओं युष्माभिस्तुतयो याश्च याश्च ब्रह्मर्षिभिः कृताः ब्रह्मणा च कृतास्तास्तु प्रयच्छन्तु शुभां मतिम्। ओं अरण्ये प्रान्तरे वापि दावाग्निपरिवारितः दास्युभिर्वावृतः शून्यगृहीतो वापि शत्रुभिः सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञप्तो वध्यो बन्धगतोऽपि वा आघूर्णितो वा वातेन स्थितः पोते महार्णवे पातत्सु चापि शस्त्रेषु सङ्ग्रामे भृशदारुणे सर्वबाधासु घोरासु वेदनाभ्यर्थितोऽपि वा स्मरन् ममैतच्चरतु नरो मुच्येत सङ्कटादो। ओं मम प्रभावात् सिंहाद्यादस्य वो वैरिणस्तथा दूरादेव पलायन्ते स्मरतश्चरितं मम। ऋषिरुवाच ओं इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रम पश्यतामेव देवानां तत्रैवान्तरधीयत। ओं तेऽपि देवा निरातङ्का स्वाधिकारान् यथा पुरा यज्ञभागभुजः सर्वे चक्रुर्विनिहतारयः। ओं दैत्याश्च देव्या निहते शुम्भे देव्या रिपौ युधि जगद्विध्वंसके तस्मिन् महोग्रे तुलविक्रमे निशुम्भे च महावीर्ये शेषाः पाताळमाययुः। ओं एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूपा जगतः परिपालनम्। ओं तयेतन्मोह्यते विश्वम् ओं सैव विश्वं प्रसूयते। ओं सा याचिता च विज्ञानम् ओं तुष्टारुद्धिं प्रयच्छति। ओं व्याप्तं तयेतत्सकलं ब्रह्माण्डं मनुजेश्वर महामाया महादेवी महाकालीं स्वरूपया। ओं सैव काले महाकाली ओं सैव सृष्टिर्भवत्यजा। ओं स्थितिं करोति भूतानां सैव काले सनातने। ओं भवकाले नृणां सैव लक्ष्मीर्वृद्धिप्रदा गृहे। ओं सैवाभावे तथा लक्ष्मीर्विनाशायोपजायते। ओं स्तुता सम्पूजिता पुष्पैः गन्धधूपादिभिस्तथा ददाति वित्रं पुत्रांश्च मतिं धर्मे गतिं शुभां। ऋषिरुवाच ओं एतत्ते कथितं भूपादेवी माहात्म्यमुत्तमम्। एवं प्रभावासा देवी ययेदन्थाद्यते जगतो। ओं विद्यातयैव क्रियते भगवद्विष्णुमायया। ओं तया त्वमेष वैश्यश्च तथैवान्ये विवेकिनः मोह्यते मोहिताश्चैव मोहमेष्यन्ति च परे।
ఓం తాముపేహి మహారాజా శరణం పరమేశ్వరీం స్తుతాః దేవైశ్చ గంధర్వైః ఋషిభిశ్చ ముముక్షుభిః ఆరాధితా సేవన్ నృణాం భోగస్వర్గాపవర్గదా శ్రీమార్కండేయ ఉవాచ इति तस्य वच श्रुत्वा सुरः स नराधिपः परिनिपत्य महाभागं संवृषुं संसृतव्रतं निर्विण्णोति ममत्वेन राज्यापहरणेन च जगामसद्यस्तपसि ओं स च वैश्यो महामुने निर्विण्णोति ममत्वेन जगामसद्यस्तपसि ओं सन्दर्शनार्थमम्बायाः नदीपुड्डमा स्थितः स च वैश्यस्तपस्तेपे देवी सूक्तं परं जपन् ओं तौ तस्मिन् पुण्ये देव्याः कृत्वा मूर्तिं महीमयीम् अरहणाञ्चक्रतुस्तस्याः पुष्पधूपाग्नितर्पणैः ओं एवं समाराधयतो त्रिभिर्वर्षैर्यथात्मनोः परितुष्टा जगद्धात्री प्रत्यक्षं प्राहचण्डिका ओं यत्प्रार्थ्यते त्वया भूपा त्वया च कुलनन्दन मत्तस्तत्प्राप्यतां सर्वं परितुष्टा ददाम्यहं श्रीमार्कण्डेय उवाच ओं ततो बभ्रे नृपो राज्यमविभ्रंश्यन्यजन्मनि अत्रैव च निजं राज्यं हतशत्रुबलं बलादु ओं सोऽपि वैश्यस्ततो ज्ञानं बभ्रे निर्विण्णमानसः ममेत्यहमिति प्राज्ञसङ्गविच्युतिकारकं देव्युवाच ओं स्वल्पैरहोभिर्नृपते स्वं राज्यं प्राप्स्यते भवान् हत्वारिपूनस्खलितं तव तत्र भविष्यति तं मृतश्च भूयः सम्प्राप्य जन्मदेवाद्विवस्वतः सावर्णिको नाम मनुर्भवान् भुवि भविष्यति ओं वैश्यवर्यत्वया यश्च वरोस्मत्तोऽभिवाञ्छितः तं प्रयच्छामि संसिद्ध्यै तव ज्ञानं भविष्यति श्रीमार्कण्डेय उवाच ओमिति दत्त्वा तयोर्देवी यथाभिलषितं वरं बभुवान्तर्हिता सत्यो भक्त्या ताभ्यामभिष्टुता ओं एवं लब्धवरो राजासुरथः क्षत्रियर्षभः ऋषेराश्रममागत्य तस्मै सर्वन्निवेद्य च ओं ततस्तदाज्ञया स्वीयं जगामनगरं प्रति हत्वा शत्रून् मदोद्रिक्तान् प्राप्य राज्यमतन्त्रितः ओं भूभुजे पृथिवीं सर्वां ततः सागरमेखां यावज्जीवं सुखं भुक्त्वाष्टमन्वन्तरे पुनः ओं सूर्याज्जन्मसमासाद्य सावर्णिर्भविता मनुः ओं वैश्यश्च निर्ममो ज्ञानी देव्याराधनतत्परः तीर्थेषु विचरन् गायन् भगवत्या गुणानथ कालादिवाहनं कुर्वन् मुक्तबन्धश्चचारः ओं एतत्ते कथितं विप्रा देव्या माहात्म्यमुत्तमं नारावतारचरितप्रभावैरुपबृंहितम् ओं य एतच्च पठे नित्यं श्रद्धया प्रयतो नरः सर्वान् कामान् वाप्नोति शतवर्षं च जीवति ओं यावज्जन्मकृतं पापं ब्रह्महत्या पुरस्सरं जपात्तु सकृदेतस्य क्षयं याति न संशयः ओं य एतत्पुस्तकं नित्यं भक्त्या सम्पूजये नरः गृहे तस्य धनं धान्यं सम्पद्वृद्धिश्च जायते ओं नाधयो व्याधयो घोरान्न च तस्करवैरिभिः पुत्रपौत्राभिवृद्धिश्च जायते चण्डिकाज्ञा इति श्रीमार्कण्डेयमहापुराणान्तर्गत देवी माहात्म्यान्तर्गतो देवी पारायणफलश्रुतिर्नाम मूलश्लोकमन्त्रविभागे नवशतीमन्त्रमालायां नवमोऽध्यायः समाप्तः पूर्णग्रन्थः।